अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहिर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशो मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्तहेतुरधिकं मुरविद्वशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थ मिन्दीवरोदरसहोदरमिन्दिराय आमीलताक्षमधिगम्य मुधा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आखेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्ये भवेन्मम भुजङ्गसयाङ्गनायाः बाह्यान्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रधा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुधालिललितो रसिकैटभारे धाराधरे स्फुरति या तटिधङ्गनेवा मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पथं प्रथमतः खलु यत्प्रभावाः माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायाः दध्याधयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयनी नयनाम्बुवः इष्टाविशिष्टमतयोऽपि मया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्टमम पुष्करविष्टरायाः गीदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलाप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवाधिदयापरायै नमोऽस्तु सारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णुरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै
नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यधानविभवानि सरोरुहाक्षी तद्वन्दनानि हरणोद्यतानि मामेव मातरनि संकलयन्तु मान्यै यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै स्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी मशेषलोकाधिनादगृहिणी अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकयामामकिञ्चनानां प्रथमं कृत्रिमं दयायः बिल्वाटवीमध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् पदाम्बोरुहपाणिपद्मं सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्थोः परिमार्जयमातारं गृह्णाते धनिकद्वारनिवासदुःखदोग्ध्रीं गृहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरमूभिर्नवहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि भाविताशयः सुवर्णधारास्तोत्रं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यः पठेन्नित्यं स कुबेरसमो भवेत् कनकधारास्तोत्रं सम्पूर्णम्।